पूर्वं किमुक्तं प्रत्यक्षादिविरोधे शास्त्रस्य मनीयस्त्वं वक्तव्यं। प्रत्यक्षस्य शास्त्रस्य विरोधः एव नास्ति। प्रत्यक्षं सन्मात्रविषयकं सच्छब्देन निर्विशेषं वस्तु विवक्षितम्। एवञ्च निर्विशेषसन्मात्रविषयकं प्रत्यक्षं शास्त्रमपि निर्विशेषं सन्मात्रं बोधयति इति कृत्वा प्रत्यक्षस्य शास्त्रस्य च विरोधः एव नास्ति इत्युक्तम्। तत्र मध्ये पृष्टं घटोऽस्ति पटोऽस्ति इत्येव प्रत्यक्षस्य आकारः। एतेषां प्रत्यक्षाणां यदि सन्मात्रमेव विषयः तर्हि वैलक्षण्यं ग्रहणानां न भवेत् इति कृत्वा एकव्यवहार हेतुत्वमेव स्यात् धारावाहिकबुद्धिवत् इति पृष्टम्। तत्र समाहितं निष्ठापत्तिरेव अंशे सर्वेषां ज्ञानानां प्रत्यक्षरूपाणां सन्मात्रमेव विषयः। एकव्यवहार हेतुत्वं च इष्टं, परन्तु लोकविरोधः वर्तते इत्युक्तं किल। लोकविरोधः नास्ति इत्यंशे अनङ्गीकारः। कथम् इति चेत् एकव्यवहारहेतुतैव स्यात् इति भवता पृष्टम्। एकव्यवहारशब्देन किम् उच्यते? घटोऽस्ति इति प्रत्यक्षं यद्व्यवहारं जनयति तमेव व्यवहारं पटोऽस्ति इति प्रत्यक्षमपि जनयति इति यदि अभिप्रायः तत् नैष्यति। कुतः इति चेत् अस्ति इति तु प्रत्यक्षस्य उल्लेखः। अस्तित्वं नाम सत्ता। घटोऽस्ति इत्यत्र अंशद्वयं व्यवह्रियते। अस्तित्वं नाम सत्ता। तत्र घटादिः घटः भेदः नाम घटाख्यः भेदः इति अंशद्वयस्य व्यवहारः घटोऽस्ति इत्यत्र। पटोऽस्ति इत्यत्र अस्तित्वं तत्र भेदः पटरूपः व्यवह्रियते। अस्तित्वांश व्यवहारः यः वर्तते स व्यवहारः प्रत्यक्षमूलकः। एवञ्च सर्वेषां प्रत्यक्षाणाम् एकव्यवहारहेतुता स्यादिति यः प्रश्नः कृतः तस्य प्रश्नस्य उत्तरम् इष्टावृत्तिरेव। परन्तु लोकव्यवहारः विरुद्धः दृश्यते किल इति चेत् घटादिभेदव्यवहारः यः वर्तते विलक्षणः सः भेदव्यवहारः भ्रान्तिमूलकः न प्रत्यक्षमूलकः। कथम् इति चेत् प्रत्यक्षम् एकक्षणमात्रवर्ति। इन्द्रियसन्निकर्षेण प्रत्यक्षं जायते। प्रत्यक्ष अनन्तरं घटादीनां भ्रान्तिः। कुतः एवं वक्तव्यम्? इदमेव प्रत्यक्षं सत्तां घटञ्च भेदं विषयीकुर्यात् इति प्रश्नः। तत्र समाधानम् उक्तम्। भेदज्ञानं प्रति आश्रयज्ञानं कारणं प्रतियोगिज्ञानं कारणम् इति स्थितिः अस्ति। एवञ्च धर्मिणः सत्तायाः ज्ञानाभावे घटादेः भेदस्य ज्ञानं न भवति। तर्हि प्रथमतः अस्तित्वज्ञानं, तदनन्तरं घटादेः ज्ञानम् इत्येव स्वीकर्तव्यम्। इदमेव ज्ञानम् अस्तित्वं घटादिकं च विषयीकरोतु इति वक्तुं तु न शक्यते। तावत्पर्यन्तम् इदं ज्ञानं न तिष्ठति। एकक्षणमात्रवृत्तीदम्। प्रथमक्षणे इदं ज्ञानं सत्तामात्रविषयकं सत्
अनन्तरक्षणे घटादिविषयकं भवति इति कथनमपि अयुक्तम्। ज्ञानम् उत्पद्यमानं प्रथमतः कमपि अंशं विषयीकरोति अनन्तरम् अन्यम् अंशं विषयीकरोति इति कथनमपि अयुक्तम्। तथा स्वीकर्तुमपि न शक्यते। एतज्ज्ञानपूर्वकं हि घटादिज्ञानम्। अतः घटादिज्ञानप्रयुक्तः यः भेदव्यवहारः सः प्रत्यक्षपूर्वकः नास्ति, भ्रान्तिमूलकः। भवतां प्रश्नः भवेत्, घटादिः प्राथमिकं यत् प्रत्यक्षं तस्य विषयः मास्तु, अनन्तरज्ञानस्य विषयः भवतु, तावता तत्प्रयुक्तः व्यवहारः नाम घटादिज्ञानप्रयुक्तः व्यवहारः भ्रान्तिमूलकः इति कथं वक्तुं शक्यते? घटादिज्ञानमपि प्रमा भवतु इति चेत् तत्र एवम् उच्यते, भेदः प्रत्यक्षेण न दृश्यते। प्रत्यक्षेण न दृश्यते चेत् भ्रान्त्या किल दृश्यते? कुतः तथा उच्यते? इदं भेदज्ञानं प्रत्यक्षं भवतु, इदं भेदज्ञानं प्रत्यक्षं भवतु इति चेत् प्रत्यक्षं तावत् एकक्षणमात्रवृत्ति इत्युक्तम्। अतः अस्तित्वविषयकं ज्ञानमेव प्रत्यक्षं। तदनन्तरं जायमानं तत्प्रयुक्तं यद् ज्ञानं तत्प्रत्यक्षं न भवति। तर्हि अनिमित्यादिरपि प्रत्यक्षं स्यात्। प्रत्यक्षपूर्विका अनिमित्तिरपि प्रत्यक्षमित्युच्येत। अतः अस्तित्वज्ञानमे प्रत्यक्षं। तत्पूर्वकं यद् ज्ञानं वर्तते तद् ज्ञानं प्रत्यक्षमिति नोच्यते। ज्ञातं वा? प्रत्यक्षं न भवति चेत् किं तत्? भ्रान्तिरेव। अनिमित्यादिः न भवति, प्रत्यक्षं तु न भवति, तर्हि आभासः एव इति अभिप्रायः। भेदः व्यवह्रियते स च व्यवहारः भ्रान्तिमूलकः इति। इदानीं किम् उच्यते अनन्तरपङ्क्त्या, किञ्च भेदो नाम कश्चित् पदार्थः न्यायविद्धि निरूपयितुं न शक्यते इति। पूर्वं प्रमाण अनुपत्तिः उक्ता भेदे। इयमेव प्रमाण अनुपत्तिः आळवन्दाश्रीसूक्त्या प्रदर्शिता वर्तते। योगपद्यक्रमायोगाद् व्यवच्छेदविधानयोः ऐक्यायोगाच्च भेदो न प्रत्यक्ष इति यो भ्रमः न प्रत्यक्ष इति पर्यन्तं पूर्वपक्षः इति यः भ्रमः इति खण्डयति आचार्यः तन्मतम्। योगपद्यं तु न भवति। योगपद्यं तु भेदस्य अस्तित्वस्य च यद् ज्ञानं तद् ज्ञानं युगपद् न भवति। कुतः? उभयोः कार्यकारणभावः वर्तते। सरि, क्रमः भवतु इति चेत् प्रथमतः अस्तित्वं गृह्यते, अनन्तरं भेदः गृह्यते इति चेत् तत्र समाधानम् उच्यते। अयमाशयः प्रत्यक्षज्ञानं युगपदेव व्यवहारद्वयं जनयति वा क्रमेण जनयति वा इति विकल्पः। इदं ज्ञानं द्वयं भिन्नकालं भवति। अतः युगपदेव व्यवहारद्वयं जनयति इति वक्तुं न शक्यते। प्रतियोगिज्ञाननिरपेक्षम् अस्तित्वज्ञानं प्रतियोगियादि ज्ञानसापेक्षं भेदज्ञानं तयोः युगपत् व्यवहारजनकत्वं तु नास्ति।
द्वितीय पक्षः कः क्रमेण व्यवहारं जनयति इति तद् वक्तुं न शक्यते प्रत्यक्षज्ञानस्य च एकक्षणवर्तित्वात् इति भाष्यग्रन्थः तत्खण्डनपरः। क्रमेण व्यवहारद्वयं प्रत्यक्षज्ञानं जनयति इति वक्तुं न शक्यते। प्रत्यक्षज्ञान एकक्षणमात्रवर्ति तद् एकं व्यवहारं जनयितुम् अलम्। द्वितीय व्यवहारात् प्राक्षणे प्रत्यक्षज्ञानं नास्त्येव, भ्रान्तिरेव वर्तते इति भाष्यस्य अर्थः। अत्र प्रमाण अनुपत्ति कथनानन्तरं प्रमेय अनुपत्तिः उच्यते। भेदो नाम कश्चित् पदार्थः न्यायविद्भिः निरूपयितुं न शक्यते इति। दुर्निरूपत्वादेव भेदाख्यं प्रमेयं नास्ति। तत्र कथं दुर्निरूपत्वं? भेदः किं वस्तुस्वरूपः उत धर्मस्वरूपः इति विचारः क्रियते। भेदः वस्तुस्वरूपः इति वक्तुं न शक्यते। कुतः? भेदः यदि वस्तुस्वरूपः, घटभेदः पटस्वरूपः इति मन्यताम्, तर्हि पटे गृहीते यथा वा पटस्य व्यवहारः भवति, अयं पटः इति व्यवहारः भवति, अथवा पटम् आहर्तुं गच्छति कायिकव्यवहारः भवति, तद्वत् स्वरूपव्यवहारवत् सर्वस्माद् भेदव्यवहारोऽपि प्रसज्यते। घटभेदः इति पटस्वरूपः, कुड्यभेदः इति पटस्वरूपः, तर्हि पटे गृहीते पटस्य व्यवहार इव घटभेदोऽपि व्यवह्रियेत, कुड्यभेदोऽपि व्यवह्रियेत, मठभेदोऽपि व्यवह्रियेत, परन्तु तथा न व्यवह्रियते किल। पटे गृहीते पट एव व्यवह्रियते, भेदो न व्यवह्रियते। तत्र वदति पटस्वरूपं गृहीतं चेदपि भिन्नः इति व्यवहारः प्रतियोगिज्ञानसापेक्षः, प्रतियोगिस्मरणसापेक्षः। प्रतियोगिस्मरणं नास्ति इति कृत्वा तदानीं भिन्नव्यवहारः नास्ति, ज्ञायते वा? पटः गृहीतः, पट एव घटभेदः, तथापि घटभिन्नः इति व्यवहारः नास्ति। कुतः इति चेत् तादृशव्यवहारं प्रति घटाख्यस्य प्रतियोगिनः स्मरणमपेक्षितं, तत् स्मरणं नास्ति, अतः भेदव्यवहारः नास्ति इति। अत्र भेदः वस्तुस्वरूपः इति मते भेदः भिन्नः इति पदयोः पर्यायत्वम्। अन्यथा भेदव्यवहारप्रसक्तिः इति ग्रन्थस्य कोऽर्थः वक्तुं शक्यते? पटे गृहीते पटव्यवहारवत् घटभेदः इत्यपि व्यवहारः स्यात् इति वक्तव्यं स्यात्, परन्तु एतादृशव्यवहारः नापाद्यते, घटभिन्नः इति व्यवहारः आपाद्यते। एवञ्च एतादृश आपादने कृते मध्ये शंका कृता, प्रतियोगिस्मरणं नास्ति अतः भेदव्यवहारो नास्ति इति। तत्र पूर्वपक्षी समाधत्ते स्वरूपस्य भेदस्य च स्वरूपत्व अविशेषात् स्वरूपव्यवहारः यथा प्रतियोगिज्ञानापेक्षो नास्ति तथा भेदव्यवहारोऽपि स्वरूपज्ञानापेक्षः नास्ति, प्रतियोगिज्ञानापेक्षः नास्ति। स्वरूपम् एव भेदः इति पक्षे घटज्ञानम् अनपेक्ष्य यथा वा पटज्ञानं भवति, पटव्यवहारः भवति, तद्वत् भेदव्यवहारोऽपि घटज्ञानापेक्षः न भवति। स्वरूपमात्र भेदवादिनो हि
प्रतियोग्यपेक्षा नोत्प्रेक्षितुं क्षमा स्वरूप भेदयोः स्वरूपत्वाविशेषात् पटस्य भेदस्य च को भेदः पटस्य भेदस्य च भेदाभावे पटव्यवहारः प्रतियोगिज्ञाननिरपेक्षश्चेत् भेदव्यवहारः प्रतियोगिज्ञानसापेक्षः इति कथं वक्तुं शक्यते तदेव वदति यथा स्वरूपव्यवहारः न प्रतियोग्यपेक्षः भेदव्यवहारोऽपि तथैव स्यात् प्रतियोगिनिरपेक्षः स्यात् प्रतियोगिनिरपेक्षः नाम प्रतियोगिस्मरणनिरपेक्षः स्यात् किञ्च हस्तः करः इति पदयोः पर्यायत्वमस्ति तद्वद् घटः भिन्नः इति पदयोरपि पर्यायत्वं स्यात् पटभेदः घटस्वरूपः किल तर्हि घटः भिन्नः इति पदयोः अपि पर्यायत्वं स्यात् अत्र कश्चित् अंशः भिन्नो नाम भेदयोगी घटः भेदः इति पदयोरपि पर्यायत्वं स्यात् इति किल वक्तव्यं भिन्नः इति कुतः निर्दिष्टं ग्रन्थकर्त्रा प्रश्नः ज्ञायते वा घटः भेदः इत्यनयोः पर्यायत्वं स्यात् इति किल वक्तव्यम् अयम् आशयः तत्र भेदः इति धर्मिस्वरूपः तर्हि भिन्नः इति पदस्य भेद इत्येव अर्थः अन्यथा किं भवति भिन्नः इत्यस्य भेदाश्रयः इति अर्थवर्णनम् यदि क्रियते तर्हि भेदापेक्षया धर्मित्वेन उल्लिखितः अन्यः स्यात् भेदापेक्षया भेदधर्मित्वेन उल्लिखितः घटपटादिः भिन्नः स्यात् अतः भिन्नः इति निर्देशस्य अभिप्रायः भेदः इत्येव नापि धर्मः धर्मत्वे सति तस्य स्वरूपात् भेदः अवश्याश्रयणीयः यदि घटे वर्तमानः भेदः घटापेक्षया भिन्नः घटस्य धर्मः इत्युच्यते तर्हि घटापेक्षया भिन्नत्वं वक्तव्यम् घटापेक्षया भिन्नत्वम् उच्यते चेत् अनवस्था अन्यथा स्वरूपमेव स्यात् यदि अयं भेदः पटे घटे वा वर्तमानः भेदः पटादिस्वरूपः पटाद्यपेक्षया भिन्नो नास्ति तर्हि किं भवति पट एव भवति घट एव भवति तर्हि पूर्वः पक्षः एव तिष्ठेत् यदि धर्म्यपेक्षया भेदस्य भिन्नत्वम् उच्यते तस्यापि भेदस्तद्धर्मस्तस्यापि इत्यनवस्था तस्य धर्मतया स्वीकृतस्यापि भेदस्य तस्यापि धर्मत्वेन स्वीकृतस्य भेदस्य धर्मीभूतात् यो भेदः सोऽपि धर्मः सावधानं पंक्त्यर्थः ज्ञातव्यः श्रुतप्रकाशिकाम् अनुसृत्य पंक्त्यर्थः ज्ञातव्यः तस्यापि भेदस्तद्धर्मः इत्यत्र तस्यापि धर्मत्वेन अङ्गीकृतस्य भेदस्यापि यो भेदः धर्मीभूतात् धर्मात् भेदोऽपि धर्मः इति धर्मतया स्वीकृतस्यापि भेदस्य स्वरूपापेक्षया यो भेदः सोऽपि तस्य धर्मतया तस्य भेदस्य धर्मतया अनवस्था पश्यतु पटे घटभेदे यः पटभेदो वर्तते घटभेदे यः पटभेदः वर्तते सः तद्धर्मः घटभेदधर्म तत् घटभेदः
तस्य धर्मः कः पटभेदः घटभेदनिष्ठो यो यः पटभेदः सः घटभेदधर्मः तदनन्तरं तस्यापि इत्यनवस्था इदानीं पश्यतु घटभेदे इदानीं पटभेदः वर्तते घटभेदनिष्ठः पटभेदः घटभेदे पटभेदे घटभेदभेदः वर्तते पटभेदे घटभेदभेदः वर्तते इदानीं घटभेदे पटभेदभेदः वर्तते पुनः पटभेदभेदे घटभेदभेदः वर्तते एवं रीत्या अनवस्था इयम् अनवस्था प्रथमतः उक्ता श्रुतप्रकाशिकायां यद्वा इति अनवस्थान्तरम् उक्तम् एक अनवस्था ज्ञायते चेत् अलं कथञ्चित् अनवस्था भगवतः अभिप्रेतः अनवस्था तु उपादिता अनवस्था तु ज्ञाता किञ्च अन्योन्याश्रयोऽपि उच्यते जात्यादिविशिष्टवस्तुग्रहणे सति भेदग्रहणे सति जात्यादिविशिष्टवस्तुग्रहणमिति अन्योन्याश्रयणम् पटत्वविशिष्टवस्तुग्रहणे घटभेदग्रहणम् भेदग्रहणे सति जात्यादिविशिष्टवस्तुग्रहणम् इति अन्योन्याश्रयः उक्तः अत्र त्रेधा अन्योन्याश्रयः उक्तः किल अस्य अर्थः श्रुतप्रकाशिकायाम् एवं वर्णितः धर्मिणि प्रतियोगिनिच गृहीते भेदग्रहणम् भेदे गृहीते धर्मि प्रतियोगिग्रहणमिति धर्मे धर्मिणि च गृहीते भेदग्रहणम् भेदे गृहीते धर्मधर्मिग्रहणमिति अयं घट इत्यत्र इदं शब्दनिर्दिष्टस्य घटजातीयत्वविशिष्टग्रहणम् पटजातीयात् भेदग्रहणपूर्वकम् अन्यथा घट अजातीयत्वविरोधात् पटात् भेदग्रहणम् इदं शब्दनिर्दिष्टस्य घटजातीयत्वग्रहणपूर्वकम् अन्यथा पटत्वप्रसंगात् एवं धर्मधर्मिग्रहणे धर्मितया प्रतियोगितया च ग्रहणे तज्जातीयत्वग्रहणे च त्रिधा अन्योन्याश्रयणम् उक्तम् इति ग्रन्थः वर्तते अयं ग्रन्थः अत्यन्तं कठिनः तत्र भावप्रकाशिकायाः तत्र यदि अनुसारं कुर्मः इतोपि काठिन्यं भवति अस्माभिः जात्यादिविशिष्टवस्तुग्रहणे सति भेदग्रहणं भेदग्रहणे सति जात्यादिविशिष्टवस्तुग्रहणमिति भाष्यस्य एवं व्याख्यानं क्रियते त्रिधा अन्योन्याश्रयणम् श्रुतप्रकाशिकायाम् इष्टम् एतस्य त्रिविधस्यापि अन्योन्याश्रयणस्य मूलम् अभेदग्रहणे सति भेदग्रहणं न भवति इत्येव पश्यतु घटः पटश्च वर्तेते घटपटयोः अभेदः यदि गृह्यते तदानीं पटः घटात् भिन्नः इति भेदग्रहणं भवति वा न भवति अभेदग्रहणं तु भेदग्रहणस्य प्रतिबन्धकम् इदं तु प्रथमतः स्थापनीयम् इदानीम् अन्योन्याश्रयं पश्यामः किमुक्तम् अभेदग्रहणे सति भेदग्रहणं न भवति इति तु प्रथमतः ज्ञातव्यम् इत्युक्तम् इदानीं पश्यन्तु पटः
घटभिन्नः इति गृह्यते। घटभेदः धर्मः पटस्य, पटस्तु धर्मी, पटस्य धर्मित्वेन घटभेदस्य धर्मत्वेन च ज्ञानम् अपेक्षितम् चेत् नाम धर्मधर्मिभावज्ञानम् अपेक्षितं चेत्, धर्मधर्मिभावो नाम धर्मित्वं धर्मत्वं च, धर्मधर्मिभावज्ञानं कयोः घटभेद पटयोः अपेक्षितं चेत् भेदज्ञानम् अपेक्षितम्। कुतः अभेदज्ञाने सति धर्मधर्मिभावज्ञानं भवति वा? अभेदे सति धर्मधर्म अभेदे गृहीते धर्मधर्मिभावज्ञानं भवति वा? न हि पटः पटस्यैव धर्मी भवति वा? धर्मी भवति? न भवति। एवञ्च अभेदग्रहणे सति धर्मधर्मिभावज्ञानं तु नास्ति। एवञ्च धर्मधर्मिभावज्ञानं प्रति भेदग्रहणम् अपेक्षितम्। धर्मधर्मिभावे गृहीते एव भेदज्ञानं भवति। यदि धर्मधर्मिभावः न गृह्यते इति मन्यते तदानीं किं भवति? अभेदज्ञानं भवति इति आयाति। अतः मया प्रथमतः उक्तम् अभेदज्ञाने सति भेदज्ञानं न भवति इति प्रथमतः ज्ञात्वा स्थापनीयमिति, स्मृत्वा स्थापनीयम्। एवञ्च धर्मधर्मिभावग्रहणे सत्येव भेदज्ञानं, भेदज्ञाने सत्येव धर्मधर्मिभावज्ञानं ज्ञातं वा अन्योन्याश्रयेण? तथैव पटः घटभिन्नः इति ज्ञानं भवति। तत्र घटः प्रतियोगित्वेन ज्ञायते, पटः धर्मित्वेन ज्ञायते। पटः घटभिन्नः इति ज्ञानं, प्रतियोगित्वेन अनियोगित्वेन च घटपटयोः ज्ञानं तयोः अभेदज्ञाने सति न भवति। तयोः अभेदज्ञाने सति अयं प्रतियोगी अयम् अनियोगी इति ज्ञानं कथं भवति? न भवति। एवञ्च भेदज्ञाने सत्येव प्रतियोगित्वेन अनियोगित्वेन च ज्ञानं तयोः। तयोः अनियोगित्वेन प्रतियोगित्वेन च ज्ञानम् अस्ति चेदेव भेदज्ञानं। तयोः आश्रयत्वेन प्रतियोगित्वेन च ज्ञानं नास्ति इति मन्यते तदानीम् अभेदज्ञानम् अस्ति इति अर्थः। पटः भेदस्य अनियोगी, पटः आश्रयः, घटस्तु प्रतियोगी इति ज्ञानं यदि नास्ति तदानीं कीदृशं ज्ञानं भविष्यति? घटपटयोः अभेदः इति ज्ञानं भविष्यति। केवलं घटत्वेन पटत्वेन ज्ञानमस्ति चेत् अनियोगित्वेन अनियोगित्वेन ज्ञानमस्ति चेदेव भेदज्ञानं तथा नास्ति। तदर्थं मया एवम् उक्तमस्ति, अभेदज्ञानम् अस्ति चेत् भेदज्ञानं तु न भवति किल? तद् मनसि पुनः आनयतु। अभेदज्ञानं कदा भवति? घटस्तु प्रतियोगी, पटस्तु अनियोगी, पटस्तु धर्मी, घटस्तु प्रतियोगी इति ज्ञानं नास्ति इति मन्यताम्। तयोर्विरोधज्ञानं नास्ति इति मन्यताम्। मया सिद्धान्ते गतं, सिद्धान्तः तदेव भविष्यति। तयोः भेदज्ञानं नास्ति इति मन्यताम्। तर्हि अभेदज्ञानम् अस्ति इति मन्यताम्। अभेदज्ञानम् अस्ति चेत् भेदज्ञानं तु न भवति। भेदज्ञानं नास्ति चेत् किं भविष्यति? अभेदज्ञानं भविष्यति। तदानीं भेदज्ञानं तु नास्ति। भेदज्ञानं नास्ति चेत् अभेदज्ञानं भवति। वस्तुस्वरूपे भेदाभेदो अन्यतरः भेदाभेदयोः अन्यतरः एव भविष्यति। भेदज्ञानं नास्ति चेत् अभेदज्ञानम् अस्ति परिशेषः किं भविष्यति? भेदज्ञानं नास्ति, तयोः भेदज्ञानं नास्ति, केवलं अयं घटः अयं पटः इति। इदानीं भेदो धर्मः इति पक्षे गच्छति। भेदः धर्मः इति पक्षे भेदः घटत्वादिरेव।
अयं घटः इति ज्ञानं मम अस्ति इत्यस्य कोऽर्थः? भेदज्ञानम् अस्ति इत्यर्थः। यदि भेदज्ञानं नास्ति इत्युच्यते तर्हि किं भवति? घटपटयोः भेदज्ञानं नास्ति, अभेदज्ञानम् अस्ति इत्यर्थः। तर्हि प्रतियोगित्वेन अनियोगित्वेन च अनयोः ज्ञानं नास्ति चेत् भेदज्ञानं तु न भविष्यति। भेदज्ञानं प्रति प्रतियोगित्वेन अनियोगित्वेन च अनयोः ज्ञानं कारणम्। वदामि प्रश्नः समीचीनः। भेदज्ञानं प्रति प्रतियोगित्वेन अनियोगित्वेन च अनयोः ज्ञानं कारणम्। अनयोः प्रतियोगित्वेन अनियोगित्वेन च ज्ञानं तावत् भेदज्ञाने सत्येव भवति। भेदज्ञानं नास्ति चेत् अभेदज्ञाने सति प्रतियोगित्वेन अनियोगित्वेन च ज्ञानं न भवति। प्रतियोगित्वेन च अनियोगित्वेन च ज्ञानं भेदज्ञानं तु न भवति इति अन्योन्याश्रयः उच्यते। इदानीं भवतां प्रश्नः, भोः पटः घटभिन्नः इति ज्ञानं प्रति पटस्य ज्ञानम् अपेक्षितं धर्मिणः, घटस्य प्रतियोगिनः स्मरणम् अपेक्षितं, तावदेव किल? प्रतियोगित्वेन ज्ञानम् अपेक्षितं वा अनियोगित्वेन ज्ञानम् अपेक्षितं वा इति भवतां प्रश्नः। सः उचितः, परन्तु अत्र आशयः ग्रन्थकर्तुः यदि भेदः धर्मः इत्युच्यते, यदि भेदः धर्मः इत्युच्यते तर्हि किम् आयाति? घटत्वस्य भेदस्य च भेदो नास्ति, पटत्वस्य च भेदस्य च भेदो नास्ति। घटभिन्नः पटः इति स्थले घटत्वस्य भेदस्य च पटत्वस्य भेदस्य च भेदो नास्ति। केवलं किञ्चित् इति ज्ञानं भवति चेत् पटः घटभिन्नः इति ज्ञानं तु न भवति किल? पटत्वेन रूपेण पटज्ञानं तु अपेक्षितं किल? तर्हि पूर्वं भेदज्ञानम् अपेक्षितं। तदेव उच्यते अनियोगित्वेन पटज्ञानम् अपेक्षितम्। आत्माश्रये भवितुमर्हति। अनियोगित्वेन ज्ञानम् अपेक्षितं। भाष्यकारैः एवमेव उक्तं जात्यादिविशिष्टवस्तुग्रहणे इति किल पङ्क्तिः अस्ति तत्र। अन्योन्याश्रयकथनकाले जात्यादिविशिष्टवस्तुग्रहणे सति भेदग्रहणम्, भेदग्रहणे सति जात्यादिविशिष्टवस्तुग्रहणम् इति किल भाष्यपङ्क्तिरस्ति। तर्हि कः अभिप्रायः? भगवतः जात्यादिरेव भेदः। जात्यादि आदिपदेन असाधारणधर्मः यः कोऽपि, कुत्रचित् जातिः कुत्रचित् अन्या आकृतिः। एवञ्च भेद प्रतियोगित्वेन अनियोगित्वेन ज्ञानम् अपेक्षितम् इति तस्य कोऽर्थः? पूर्वं भेदज्ञानम् अपेक्षितम् इत्यर्थः। पूर्वं भेदज्ञानम् अपेक्षितम् इति। पुनः वदामि, द्वितीय अन्योन्याश्रयेण पुनः वदामि, पटः घटभिन्नः इति भेदज्ञानं तयोः अभेदज्ञाने सति न भवति। अभेदज्ञाने सति न भवति, तर्हि भेदज्ञाने सति भवति इत्यर्थः। अस्तु, भेदज्ञाने सत्येव पटः घटभिन्नः इति भेदज्ञानम् अभेदज्ञाने सति न भवति। अभेदज्ञाने सति न भवति। एवञ्च भेदज्ञाने सति अभेदज्ञाने सति न भवति। तर्हि कोऽर्थः? भेदज्ञानात् पूर्वं किम् अपेक्षितम्? तयोः प्रतियोगित्वेन अनियोगित्वेन च ज्ञानापेक्षितम्। प्रतियोगित्वेन अनियोगित्वेन च ज्ञानार्थं भेदज्ञानापेक्षितम्। भेदज्ञानार्थं प्रतियोगित्वेन अनियोगित्वेन च ज्ञानापेक्षितम्। अत्र भवतां प्रश्नः, भेदज्ञानार्थं प्रतियोगित्वेन अनियोगित्वेन च ज्ञानापेक्षितम् इत्युच्यते किल? कुतः? प्रतियोगिनः अनियोगिनः ज्ञानापेक्षितं किल इति चेत् अभिप्रायः, प्रतियोगित्वेन अनियोगित्वेन च ज्ञानापेक्षितम् इत्यस्य घटत्वादेः एव भेदरूपत्वात्
घटादेर्ज्ञानम् अपेक्षितम् इत्युक्तौ घटत्वेन ज्ञानम् अपेक्षितम्, पटत्वेन ज्ञानम् अपेक्षितम् इत्यर्थः। पुनः कः प्रश्नः भवेत् भवताम्? अनियोगित्वेन किल अपेक्षितम् इत्युक्तम्, घटत्वेन अपेक्षितम् इति भवता इदानीम् उच्यते। पूर्वापरविरोधः भवति, पूर्वापरविरोधः भवति इति चेत् तत्र अयम् आशयः, घटत्वमेव अनियोगित्वम्, घटत्वमेव प्रतियोगित्वम्, पटत्वमेव अनियोगित्वम् इति स्वीकृत्य इदम् अन्योन्याश्रयेण उपपादयितुं शक्यते। घटत्वपटत्वयोः ज्ञानाभावे तादृशभेदज्ञानं तु न भवति इति अनुभवसिद्धम्। घटत्वपटत्वयोरेव प्रतियोगित्व अनियोगित्वरूपत्वं स्वीक्रियते इति इदम् अन्योन्याश्रयेण उपपादयितुं शक्यते इति एकः समाधिः। अथवा यः भेदः धर्मः इति वदति तस्मिन् पक्षे केवलं घटपटयोः ज्ञानेन भेदज्ञानं तु न भवति। घटपटयोः प्रतियोगित्वेन अनियोगित्वेन च ज्ञानम् अपेक्षितं वर्तते। भेदः यदि घटत्वाद्यपेक्षया भिन्नः तदानीं तु घटज्ञानम् अस्ति चेत् पटज्ञानम् अस्ति चेत् तत्र भेदज्ञानं भवति इति वक्तुं शक्यते। यदि भेदः धर्मस्वरूपः घटत्वादिस्वरूपः इत्युच्यते तर्हि किम् आयाति? पटे गृहीते भेदोऽपि गृहीतः इति प्रश्नः भवति किल? पटः गृहीतश्चेत् पटत्वं गृहीतं, पटत्वमेव भेदश्चेत् पटे गृहीते भेदोऽपि गृहीतः। तत्र पुनः पटत्वज्ञानं प्रतियोगिस्मरणसविपेक्षं नास्ति, परन्तु भेदत्वेन तस्य ग्रहणं सः सिद्धान्तः। पटत्वे गृहीते भेदो गृहीतः इति वक्तव्यं, परन्तु पटः घटात् भिन्नः इति व्यवहारः नास्ति। पटात् भिन्नः इति व्यवहारः नास्ति। पटः घटात् भिन्नः इति व्यवहारः नास्ति। सव्यवहारः उपपादनीयश्चेत् भेदज्ञानं तु अन्यत्, भेदज्ञानं तु अन्यत् इति वक्तव्यं। तर्हि तु किमायाति? प्रतियोगित्वेन अनियोगित्वेन च पूर्वज्ञानम् अपेक्षितम् इति। अयं भावः अद्वैतिभिः भेदः धर्मस्वरूपः इति पक्षे अयं सारः। मया पूर्वोक्ताः कल्पाः त्यज्यन्तां, भाष्यार्थः एवमेव वर्तते। इदं तु अद्वैतिमतम्, अद्वैतिमतस्य अनुवादः क्रियते। यदि भेदः धर्मस्वरूपः तर्हि पूर्वं प्रतियोगित्वेन अनियोगित्वेन च घटपटयोः ज्ञानम् अपेक्षितम्। तथा ज्ञानं यदि न भवति तर्हि भेदज्ञानं न भवति। भेदज्ञाने सत्येव प्रतियोगित्वेन अनियोगित्वेन च ज्ञानं भवति इति अन्योन्याश्रयः उच्यते। अत्र प्रश्नः, मया तु निगमनं क्रियते, पूर्वोक्तं सर्वं त्यज्यताम्। अत्र प्रश्नः कः? प्रतियोगित्वेन अनियोगित्वेन ज्ञानं कुतः? प्रतियोगिनः अनियोगिनश्च ज्ञानम् अस्ति चेत् अलं किल इति प्रश्नः। तर्हि अन्योन्याश्रयः न भवति किल इति। परन्तु तेषाम् अभिप्रायः पृष्ठानां प्रतियोगित्वेन अनियोगित्वेन च ज्ञानम् अपेक्षितम् इत्येव। तथा ज्ञानं यदि न भवति भेदज्ञानं न भवति इति तेषाम् अभिप्रायः। कुतः एवम् उच्यते इति चेत् पश्यतु, नैयायिकाः एवं ब्रुवन्ति, घटस्य ज्ञानम् अनियोगिनः पटस्य ज्ञानम् अस्ति, भेदज्ञानं भवति इति। तथा अत्र वक्तुं न शक्यते। यावत्पर्यन्तं भेदः धर्मः इति स्वीक्रियते
तावत्पर्यन्तं प्रतियोग्यनियोगिनोः तत्त्वेन ज्ञानं विना भेदज्ञानं वक्तुं न शक्यते। कुतः इति चेत् भेदः धर्मः किल, तर्हि अभेदोऽपि धर्मः। भेदः धर्मश्चेत् अभेदोऽपि धर्मः, तर्हि अभेदज्ञानकाले भेदज्ञानं भवतु। घटपटयोः अभेदज्ञानमस्ति, तदानीमपि घटज्ञानमस्ति पटज्ञानमस्ति, कुतः भेदज्ञानं नास्ति इति प्रश्नः भवति वा न वा? तर्हि किं समाधानं वक्तव्यम्? अभेदज्ञाने सति भेदज्ञानं न भवति इति वक्तव्यं। कुतः इति प्रश्ने अभेदज्ञानं यदा भवति तदानीम् अनियोगित्वेन प्रतियोगित्वेन च ज्ञानं नास्ति इति वक्तव्यम्। ज्ञायते वा? एवञ्च अनियोगित्वेन प्रतियोगित्वेन च ज्ञानं तयोः अस्ति चेदेव भेदज्ञानम्। अन्यथा अभेदज्ञानकालेपि भेदज्ञानं स्यात्, तदानीमपि प्रतियोगिनः अनियोगिनश्च ज्ञानमस्ति किल। वस्तुतः प्रतियोगिनः वस्तुतः अनियोगिनश्च ज्ञानमस्ति किल, कुतः न जायते? अतः तैः एवम् उच्यते, प्रतियोगित्वेन अनियोगित्वेन च पूर्वं ज्ञानम् अपेक्षितम्, तदानीमेव भेदज्ञानं भवति। अभेदज्ञानकाले तत् नास्ति इति वक्तव्यं, तर्हि अन्योन्याश्रयः। भेदज्ञाने सति प्रतियोगित्वेन अनियोगित्वेन च ज्ञानं, प्रतियोगित्वेन अनियोगित्वेन च ज्ञाने सति भेदज्ञानम् इति अन्योन्याश्रयः। इदानीं ज्ञातं वा? पूर्वं मया उक्तं सर्वमपि किञ्चित् प्रयत्नरूपेण उक्तमस्ति, तत्सर्वं त्यज्यताम्। तृतीयः अन्योन्याश्रयः पटस्य घट अभिलक्षणत्वज्ञानम् अस्ति इति मन्यताम्। तदानीं पटः घटभिन्नः इति ज्ञानं भवति वा? पटः घट अविलक्षणः, घट अभिसजातीयः, घट अभिसजातीयः पटः इति ज्ञानम् अस्ति चेत् तदानीं पटः घटभिन्नः इति ज्ञानमस्ति वा? न भवति। एवञ्च पटस्य घटभेदज्ञानं प्रति घटविजातीयत्वज्ञानं कारणम्। घटविजातीयत्वज्ञानं नाम घट आवृत्तिधर्मवत्वज्ञानं। घट आवृत्तिधर्मवत्वज्ञानं हि भेदज्ञानं विना न भवति। भेदज्ञानं विना न भवति। तत्र अन्योन्याश्रयस्तु ज्ञातः। घट अविसजातीयत्वज्ञाने सति पटः घटभिन्नः इति ज्ञानं न जायते। एवञ्च घटभेदज्ञानं प्रति घटविजातीयत्वज्ञानं कारणम्, घटविजातीयत्वज्ञानं प्रति घटभेदज्ञानं कारणम्। अत्र प्रश्नः, घटविजातीयत्वज्ञानं प्रति घटभेदज्ञानं कुतः कारणम् इति। घटविजातीयत्वं नाम घटावृत्तिधर्मवत्वम्। घटावृत्तिधर्मवत्वज्ञानं प्रति घटभेदज्ञानं कारणम्। कुतः? यदि घटाभिन्नः अयम् इति ज्ञानं भवति तर्हि घटविजातीयत्वं कथं भवति? घटविजातीयत्वं कथं ज्ञायेत? यदि घटकलशयोः एकत्वं ज्ञायते तर्हि घटावृत्तिधर्मवत्वज्ञानं भवति वा? न भवति किल। एवञ्च अयं तृतीयः अन्योन्याश्रयः। एवं रीत्या अन्योन्याश्रयः अत्र वक्तव्यः। एवम् अन्योन्याश्रयः उच्यते चेत् भाष्यपङ्क्तेरपि अन्वये क्लेशः नास्ति। जात्यादिविशिष्टवस्तुग्रहणे सति भेदग्रहणम् इत्युक्तवान् भगवान्। तत्र जात्यादिविशिष्टवस्तुग्रहणे सति इत्यस्ति किल। जात्यादि इति तत्र असाधारणधर्मः। तद्विशिष्टवस्तुग्रहणे सति भेदग्रहणम्
भेदग्रहणे सति जात्यादिविशिष्टवस्तुग्रहणम् अत्र आदिपदेन धर्मित्वं धर्मत्वं प्रतियोगित्वम् अनियोगित्वं सर्वं स्वीक्रियत। एवम् अन्योन्याश्रयत्रयनिरूपणं तत्र युक्तमेव वर्तते। इदं श्रुतप्रकाशिक अनुसार्यपि वर्तते। अत्र शतदूषण्याम् अन्यथापि अन्योन्याश्रयः उक्तः। विधानं व्यवच्छेदः इति वस्तुद्वयं स्वीकृत्य विधानं किं स्वरूपं, विधानं नाम भावपदार्थः, व्यवच्छेदो नाम अभावपदार्थः। विधानं व्यवच्छेदश्च किं स्वरूपं, किं स्वरूपे इत्यादिकं किं स्वरूपौ इति विचार्य तत्र अन्योन्याश्रयः उक्तः। तत्र महाचार्यैः तत्र विस्तरेण अन्योन्याश्रयस्य निरूपणं कृतम्। एवञ्च भेद इति पदार्थः दुर्निरूपः, पदार्थ एव दुर्निरूपः, तस्य प्रमाणमपि नास्ति। अत्र अन्यदपि भवतां सविधे वक्तव्यमस्ति। अस्तित्वं तद्भेदश्च व्यवक्रियते इत्यत्र तस्य भेदः इति व्याख्यानं वर्तते। आचार्याणां व्याख्यानं तस्मिन् भेदः इत्येव, तस्य भेदः इत्यपि व्याचक्षते केचित्। तस्मिन् भेदः इति व्याख्यानम् आचार्ये इष्टं वर्तते। इतः परं किञ्च घटोऽस्ति पटोऽस्ति इति ग्रन्थेन सन्मात्रमेव परमार्थः, भेदाः अपरमार्थाः इति प्रतिपादयति। घटोऽस्ति पटोऽस्ति, घटः अनुभूयते पटः अनुभूयते इति सर्वे पदार्थाः सत्ता अनुभूति घटिताय एव दृश्यन्ते। घटोऽस्ति पटोऽस्ति कुड्यमस्ति कुसूलमस्ति सर्वम् अस्ति अस्ति अस्ति। अस्तित्वं सत्ता सर्वत्र अनुवर्तते। घटपटादयस्तु व्यावर्तमानाः। इदमेव व्यावर्तमानत्व अनुमानम् इत्युच्यते। व्यावर्तमानत्वेन घटादयः अपरमार्थः, अनुवर्तमानत्वेन सत् परमार्थः इति अनुमानद्वयम् अत्र विवक्षितम्। तथैव पश्यन्तु, अनुभूयते अनुभूयते इति। अनुभूयते नाम अनुभूतिः, अनुभूतिः ब्रह्म, अनुभूतिः सत् सत्ता सर्वं चैतन्यस्यैव वाचकम्। अत्र पश्यन्तु, सत्तानुभूति घटिताय एव पदार्थाः दृश्यन्ते। सर्वासु प्रतिपत्तिषु सन्मात्रम् अनुवर्तमानं दृश्यते इति अनुवर्तमानत्वात् परमार्थः सन्मात्रम्। विशेषास्तु भेदाः व्यावर्तमानत्वेन अपरमार्थः रज्जुसर्पादिवत्। अत्र पश्यन्तु, रज्जौ सर्पः इति बुद्धिः भवति। रज्जौ भूविदलनम् इति बुद्धिर्भवति। रज्जौ अम्बुधारा इति बुद्धिर्भवति। एते सर्वेपि पदार्थाः व्यावर्तमानाः। रज्जुस्तु परमार्थसति। तथा च इदमुच्यते, अधिष्ठानतया अनुवर्तमाना रज्जुः सत्य। मुण्डकोपनिषति सत्येन लभ्यः इत्यस्ति। सत्येन लभ्यः परमात्मा इत्यस्ति। सत्यमेव जयति नामृतम् इत्यस्ति। तत्र सत्यशब्दस्य अर्थः कः? भूतहितवचनम् इति। भूतहितवचनम् इति प्रसङ्गात् मया उच्यते। तत्र सत्यशब्दस्य अर्थः सत्येन लभ्यः इति। ब्रह्मसत्यं निरुपाधिकसत्यम् इत्युच्यते किल, तत्र सत्यशब्दस्य अर्थः नित्यम् इत्यर्थः। अस्मत् सिद्धान्ते मया उच्यते।
इदानीं तु अद्वैतसिद्धान्तः किल प्रचलति व्यावर्तमानाः सर्प भूदळन अम्बुधारादयः अपरमार्थाः भूविदळनम् इति मया शब्दः उच्यते भूदळनम् इति शब्दः अत्र अर्थवर्णने क्लेशः भवति तत्र अनुमानं भवता किम् उक्तम् घटादयः अपरमार्थाः व्यावर्तमानत्वं रज्जुसर्पादिवत् तत्र उच्यते रज्जुसर्पः स्वीक्रियते रज्जुसर्पस्तावत् रज्ज्वाद्यधिष्ठान याथार्थ्यज्ञानेन बाध्यते किं भवति याथार्थ्यज्ञानं नायं सर्पः रज्जुरेषा नायं सर्पः रज्जुरेषा इति याथार्थ्यज्ञानेन बाध्यते कः सर्पः एवञ्च सर्पस्य तस्य अपारमार्थ्ये कारणं किं बाधितत्वम् उपाधिः घटादयस्तु न बाध्यन्ते अस्माकम् अयं घटः इति बुद्धिर्भवति अयं पटः इति बुद्धिर्भवति घटपटादयः बाध्यन्ते वा न बाध्यन्ते घटपटादीनां बाधितत्वं नास्ति ज्ञायते एवञ्च बाधितत्वम् उपाधिः साध्यव्यापकत्वे साधनाव्यापकत्वे साध्यम् अपारमार्थ्य व्यापकत्वं बाधितत्वे रज्जुसर्पादौ दृष्टान्ते दृष्टम् पक्षैः घटादौ व्यावर्तमानत्वमस्ति बाधितत्वं नास्ति एवञ्च बाधितत्वम् उपाधि भवदीय अनुमाने इति उच्यते बाधितत्वम् उपाधिरिति सिद्धान्तिना पृष्टम् तत् सम्यक् अवगम्यते उच्यते इति सिद्धान्तः क्रियते अद्वैतिना तत्र क्लेशः घटादौ दृष्टा व्यावृत्तिस्था किं रूपेति विवेचनीयम् इति तत्र सपक्षेषु सर्वत्र विद्यमानः पक्षे अविद्यमानः उपाधिः भवति सामान्यतः अत्र पक्षे विद्यमानत्वमेव वर्तते बाधितत्वस्य इति प्रतिपादयति अद्वैती अस्मदाचार्यैः उच्यते साधनव्यापकत्वम् अत्र वर्तते इति किं घटोऽस्तीत्यत्र पटाद्यभावः सिद्धं तर्हि घटोऽस्तीत्यनेन पटादीनां बाधितत्वम् अत्र एवम् उच्यते संवादफलभूता वा उत बाधफलभूता वा इति पृच्छ्यते घटादौ व्यावर्तमानत्वं यत् दृष्टं तद् व्यावर्तमानत्वं संवादफलभूतं वा उत बाधफलभूतं वा संवादो नाम घटसत्व ग्राहक प्रमाणम् घटसत्वग्राहकं प्रमाणं तत्र अस्ति वा घटसत्वग्राहकप्रमाणं तत्र अस्ति चेत् तेन व्यावर्तमानत्वम् उच्यते वा इति चेत् तत्र भावग्राहकप्रमाणं संवादः अभावग्राहकप्रमाणं बाधः किल घटादौ पटादीनां व्यावृत्तिः उच्यते अत्र
अत्र घटोऽस्ति इत्युच्यते। अत्र घटोऽस्ति इति प्रतीयमाने विषये पटस्य बाधितत्वम् उच्यते भवता। इदं बाधितत्वम् उच्यते। घटोऽस्ति इत्यत्र विषये पटाभावः वर्तते किल, सः संवादफलभूतो वा बाधफलभूतो वा इति चेत् घटादौ दृष्टा पटव्यावृत्तिः पटसत्त्वग्राही प्रमाणफलभूता इत्युच्यते चेत् तद् वक्तुं न शक्यते। पटसत्त्वग्राही यत् प्रमाणं प्रत्यक्षादिकं तेन अत्र पटाभावः दृश्यते वा? अत्र घटोऽस्ति इति ज्ञानमस्ति। तद्विषयभूतः यः कश्चित् पदार्थः तत्र पटो नास्ति इत्युच्यते। पटाभावः, पटः व्यावर्तमानः इत्युच्यते। व्यावर्तमानत्वं नाम अभावः, पटाभावः। तत्र यः पटाभावः भवति सः पटाभावः संवादफलभूतः इति वक्तुं न शक्यते। पटसत्त्वग्राहकप्रमाणेन पटाभावो ज्ञातो वा? तर्हि परिशेषात् किं वक्तव्यम्? पटाभावप्रमाणेन पटाभावग्राहकप्रमाणफलम्, इयं व्यावृत्तिः, इदञ्च व्यावर्तमानत्वं पटाभावग्राहकप्रमाणेनैव लभ्यते। तर्हि किम् आयाति? तत्र पटाभावः अस्ति इत्यायाति। पटाभावः अस्ति इत्यायाति। व्यावर्तमानत्वं पक्षे अस्ति। तत्र व्यावर्तमानत्वं पक्षे अस्ति इत्युच्यते। सिद्धान्तिना किम् उक्तं? बाधितत्वं पक्षे नास्ति, पटादौ नास्ति इत्युक्तं। सः वदति बाधितत्वं पक्षे नास्ति इत्युच्यते भवता, बाधितत्वं पक्षे अस्ति इति मया उच्यते। कथम् इति चेत् इयं भवता व्यावृत्तिः स्वीक्रियते पक्षे, बाधितत्वं न स्वीक्रियते इत्युक्तम्। पटादौ व्यावर्तमानत्वं स्वीक्रियते, बाधितत्वं न स्वीक्रियते इत्युक्तम् सिद्धान्तिना। अद्वैती वदति व्यावर्तमानत्वं यद्भवता स्वीक्रियते तत् बाधफलभूतम्। तर्हि व्यावर्तमानत्वं स्वीक्रियते चेत् तद् अविनाभूतं, बाधितत्वं कुतः नास्ति? तत्र बाधितत्वम् अस्ति इति कथनकाले अद्वैतिना विवेचितं। किं संवादेन इदं व्यावर्तमानत्वं लब्धं वा, बाधेन लब्धं वा? घटः अस्ति इत्यत्र पटस्य यः अभावः वर्तते अयं पटाभावः व्यावर्तमानत्वशब्दार्थः, पटव्यावृत्तिः। इदं व्यावर्तमानत्वं बाधफलभूतं, संवादफलभूतं कथं भवति? पटग्राहकप्रमाणेन पटाभावः अत्र उपस्थापितो वा? नोपस्थापितः। तर्हि पटग्राहकप्रमाणं नास्ति, पटाभावग्राहकप्रमाणमेव अस्ति। पटाभावग्राहकप्रमाणमेव बाधप्रमाणम्। बाधप्रमाणेन उपस्थापितं व्यावर्तमानत्वम् अत्र अस्ति इति स्वीकृत्य बाधो नास्ति इति कथम् उच्यते भवता? ज्ञातं वा? अत्र अनुपत्तिः नास्ति किल? अतः बाधफलभूता विषयनिवृत्तिर्व्यावृत्तिः, बाधफलभूता बाधकप्रमाण
प्रयुक्तं व्यावर्तमानत्वम् अस्ति इत्युक्त्वा बाधितत्वं नास्ति कथा कथं भवता उच्यते? सा व्यावर्तमानानाम् अपारमार्थ्यं साधयति। इयं पङ्क्तिः किञ्चित् काठिन्येन व्याख्येया। अस्मदाचार्यैः इदमेव उक्तम्। साधनव्यापकत्वम् आगच्छति, बाधितत्वं पक्षे एव अस्ति इति अस्य अर्थः इत्युक्तम्। तत् कथं लभ्यते तेषाम् आशयः कः इति तु अत्र उच्यते। बाधफलभूत व्यावृत्तिः इति ग्रन्थेन आशयस्य स्फुटीकरणं वर्तते। साधनव्यापकत्वं कथम् इति। सा व्यावर्तमानानाम् अपारमार्थ्यं साधयति। रज्जुवत् सन्मात्रम् अबाधितम् अनुवर्तते। रज्जुः इव सन्मात्रम् अबाधितम् अनुवर्तते। तस्मात् सन्मात्रातिरेकि सर्वम् अपरमार्थः। प्रयोगश्च भवति सत् परमार्थः अनुवर्तमानत्वात् रज्जुसर्पादौ रज्ज्वादिवत्। घटादयः अपरमार्थः व्यावर्तमानत्वात् रज्ज्वाद्यधिष्ठानसर्पादिवत् इति। एवं सति अनुवर्तमान अनुभूतिरेव परमार्थः सैव सती। इतः परम् अनुभूतेः स्वप्रकाशत्वम् उपपादयितुं ग्रन्थं रचयति। ननु च सन्मात्रम् अनुभूतेर्विषयतया ततो भिन्नम्। अनुभूतिः सत्स्वरूपा इत्युच्यते। अनुभूतेः सत् विषयः किल। विषयविषयीभावः भेदव्याप्यः। विषयविषयीभावे स्वीकृते सति अभेदः कथं भवितुमर्हति। अनुभूतिः सती इति भवता कथं सैव सती इति ग्रन्थः कथम् उपपन्नः इति चेत् नैवं। भेदो हि प्रत्यक्ष अविषयत्वात् दुर्निरूपत्वाच्च पुरस्तादेव निरस्तः। भेदस्तु अस्माभिः कश्चित् पदार्थे एव नास्ति इत्युक्तम्। अतः सन्मात्रपदार्थः यः सत् शब्दवाच्यः यः वर्तते तस्य अनुभूतेश्च परस्परं भेदः वक्तुं न शक्यते। तेन किं भवति? भेदः निरस्तश्चेत् भेदव्याप्यः विषयविषयीभावः अपि गच्छति। वन्यभावे धूमः न भवति किल। वन्यभावे धूमः न भवति। तद्वत् अत्रापि विषयविषयीभावोऽपि न भवति। भेदः निरस्तश्चेत् तद्व्याप्यः विषयविषयीभावः कथं भवितुमर्हति। अत एव सतः अनुभूतिविषयभावोऽपि न प्रमाणपदवीम् अनुसरति। तस्मात् सत् अनुभूतिरेव। सा च स्वतःसिद्धा अनुभूतित्वात्। अनुभूतिः स्वतःसिद्धा भवति। स्वतःसिद्धा इत्यस्य कोऽर्थः इति चेत् स्वप्रकाशात्। अनुभूतित्वात् अनुभूतिः स्वप्रकाशात् अनुभूतित्वात्। यत् अन्यतः सिद्धं भवति तत् अनुभूतिर्न भवति। यथा घटः। घटः अन्यज्ञानविषयः भवति। अन्यज्ञान नाम स्वापेक्षया भिन्नं यद् ज्ञानं तद्विषय। अन्यज्ञानं नाम द्वितीयं ज्ञानमिति नार्थः। स्वापेक्षया भिन्नं यत् ज्ञानं तेन सिद्ध्यति तद्विषयी भवति यत् तत् अनुभूतिः न भवति। तदेव वदति अन्यतः सिद्धौ घटादिवत् अननुभूतित्वप्रसङ्गः। अनुभूतिर्यदि ज्ञानविषयः तर्हि अननुभूतिः स्यात् घटादिवत्। किञ्च इति ग्रन्थः तत्र वदति
अनुभूतिः स्वतः सिद्धा अनुभूतित्वात् इत्युक्तम्। अत्र कश्चित् प्रश्नः, अनुभूतिः स्वतः सिद्धा भवतु, अन्यतः सिद्धिः कुतः वार्यते? अन्यतः सिद्धिः कुतः वार्यते इति प्रश्नः। तत्र वदति, अनुभूतिः यदि अन्याधीन प्रकाश भवति तदानीम् अननुभूति स्यात् इत्युक्तम्। किञ्च इत्यनेन किम् उच्यते इति चेत् अनुभूतेः अनुभवापेक्षापि वक्तुं न शक्यते, सत्त एव प्रकाशमानत्वात्। यद्वस्तु सत्त पूर्वं तु व्यतिरेकमुखेन उक्तम्, अनुभूतिः अन्यापेक्ष प्रकाशः न भवति, तथा सति अननुभूति स्यात्। अनुभूतेः अन्याधीन प्रकाशत्वे अननुभूतित्वं स्यात् इति व्यतिरेकमुखेन उक्तम्। इदानीम् उच्यते अनुभूतिः अन्याधीन प्रकाशः न भवति, अन्यस्याः वित्तेः अपेक्षा तत्र नास्ति, सत्त एव प्रकाशमानत्वात्। अनुभूति कथं प्रकाशते? सत्त एव एवकारेण व्यापकत्वं विवक्षितम्, स्वसत्ता व्यापक प्रकाशकत्वम्। अनुभूतिश्चेत् अवश्यं प्रकाशते एव, सत्त एव प्रकाशमानत्वात्। सत्त एव स्वसत्ता भिन्न अपेक्षा भावः एवकारेण उच्यते। स्वसत्ता भिन्न निरपेक्षत्वम् उच्यते। स्वसत्ता भिन्न निरपेक्षत्वम् इत्यस्य कोऽर्थः? सत्ता व्यापक प्रकाशकत्वम् इति। यदि अन्यापेक्षा वर्तते तदानीं व्यापकत्वं भज्यते। कदाचित् अन्यस्य अभावे प्रकाशो न स्यात्। स्वसत्ता व्यापक प्रकाशकत्वम् न हि अनुभूतिर्वर्तमाना तदेव व्यापकत्वं निरूपयति, न हि अनुभूतिर्वर्तमाना घटादिवत् अप्रकाशः दृश्यते, येन परायत्तप्रकाशः स्वीक्रियते इति। अनुभूतिः परायत्त प्रकाश कदापि न भवति। ज्ञानं परप्रकाशम् वस्तुत्वात् घटादिवत् इति अनुमानं प्रत्यनुमानं। ज्ञानं परप्रकाश्यं वस्तुत्वात् घटवत् भासमानत्वाद् वा इति अनुमानं प्रत्यनुमानम् अत्र विवक्षितम्। तस्य प्रत्यनुमानस्य खण्डनं क्रियते सत्त एव प्रकाशमानत्वात् इति। ज्ञानं परप्रकाश्यं न भवति, सत्त सुसत्ता व्यापक प्रकाश वत्वात् इति। संवित् सिद्धौ उक्तां पंक्तिमत्र स्थापयति श्रुतप्रकाशिका। यदि अप्रकाशमानाधिः कदाचित् अवतिष्ठते इति आरभ्य घटादाविव तत्रापि कल्पनीयं प्रकाशनम् इति तत्र उक्तमस्ति। भेदस्तु नातिरिक्तपदार्थः वस्तुस्वरूपं वा इत्युक्तं। तर्हि अद्वैतसिद्धान्ते कथं व्यावृत्तिर्नाम भेदः न वस्तुस्वरूपः? अद्वैतसिद्धान्ते भेद एव नास्ति किल। भेदश्चेत् भवता तत्र पृष्टव्यमासीत्, इदानीं पृच्छते। भेदः वस्तुस्वरूपोऽपि न भवति, धर्मस्वरूपोऽपि न भवति, तर्हि भेदः पदार्थः एव नास्ति। भेदश्चेत् वस्तुस्वरूपस्य धर्मस्वरूपस्य तत्र विशेषाभावकूटमस्ति चेत् सामान्याभावः। अनुत्तरव्यावृत्तिः परिच्छिन्नव्यावृत्तिः सा च स्वरूपः एव ब्रह्मस्वरूप एव ब्रह्मस्वरूपमेव इत्युक्तं। तर्हि तत्र वस्तुरूपत्वमेव स्वीक्रियते। तत्सर्वं तु वस्तुस्वरूपमिति किल उच्यते। तत् वस्तुस्वरूपत्वे तु दोषः भवता इदानीं प्रश्नः क्रियते, अद्वैतिभिः भेदः न स्वीक्रियते चेत् व्यावृत्तिः इति शब्दः स्वीक्रियते। व्यावृत्तिः अभावः, व्यावृत्तिः भेदस्वरूपः नास्ति, अत्यन्ताभावरूपः इति स्वीक्रियते।
तर्हि अत्यन्ताभावः स्वीक्रियते चेत् अत्यन्ताभावः भेदव्याप्यः किल अत्यन्ताभावस्य चेत् भेदः भवति किल भेदः कुतः न स्वीक्रियते प्रश्नः भवति एतत् सर्वं व्यवहारार्थम् उच्यते वस्तुतो भेदः नास्ति इत्युच्यते अद्वैतिनः भेदः व्यावहारिकः इति वदन्ति अनृत जडपरिच्छेद अनृतभेदः जडभेदः परिच्छिन्नभेदः इत्युच्यते नाम तद् सर्वं ज्ञानार्थम् उच्यते वस्तुतः अनृतभेदः इति कश्चित् पदार्थः वास्तविकः तैः न स्वीक्रियते किल तदानीमेव प्रष्टव्यमासीत् येन परायत्तप्रकाश अभ्युपगम्येत इति ग्रन्थः अथैवं मनुष्ये उत्पन्नायामपि अनुभूतौ विषयमात्रम् अवभासते अयं कश्चित् पक्षः मीमांसकः ते प्राकट्यं ज्ञातता अतिशयः प्रकटत्वम् इत्यादि शब्दैः कञ्चित् धर्मं स्वीकुर्वन्ति तेन धर्मेण विषयनिष्ठेन ज्ञानजन्येन ज्ञानस्य अनुमितिं स्वीकुर्वन्ति इति स्थितिः तं पक्षम् इदानीं प्रतिपाद्य खण्डयति उत्पन्नायामपि अनुभूतौ विषयमात्रम् अवभासते विषयमात्र अवभासते ज्ञानं तु नावभासते ज्ञानस्य स्वप्रकाशत्वं तु नास्ति विषयमात्रम् अवभासते घटः अनुभूयते अस्माभिः सुलभतया ज्ञातुं शक्यते घटो ज्ञातः इति तत्र घटस्य अनुभवः वर्तते अनुभूतत्वेन घटस्य अनुभवः वर्तते विषयमात्रम् अवभासते न हि कश्चित् घटः अयमिति जानन् तदानीमेव अविषयभूताम् अनिदं भावाम् अनुभूतिमपि अनुभवति तत्र घटोऽयमिति विज्ञाने घटमात्रं प्रकाशते ज्ञानं तु न प्रकाशते इति मीमांसकानां रीतिः तत्र विषयमात्रम् अवभासते इत्युक्तम् तत्र कश्चित् पृच्छति अयं घटः इति यदा ज्ञानं भवति तत् प्राथमिकज्ञानमिति भवता उच्यते अहं वदामि घटं जानामि इत्येव प्राथमिकज्ञानम् इति तदानीं घटोऽपि ज्ञायते ज्ञानमपि ज्ञायते किल चेत् तत्र वदति प्राथमिकज्ञानम् अयं घटः इत्येव तत्र विषयः कः भवति घटः अविषयभूतः ज्ञानादिः विषयभूतः घटादिः अविषयभूतं ज्ञानं तत्र कथं तत्र अनुभवविषयः भवितुमर्हति कुतः अविषयभूतत्वम् अनिदं भावाम् इत्यनेन उच्यते इदं भावः नाम पुरोवर्तित्वम् पुरोवर्तित्व अनाक्रान्तम् इदं ज्ञानं यतः अतएव अविषयभूतम् एवञ्च पुरोवृत्तित्व अनाक्रान्तम् अतएव अविषयभूतम् इदं ज्ञानम् अयं घट इति ज्ञाने विषयः इति कथं वक्तुं शक्यते श्रुतप्रकाशिकायाम् एवं हेतुहेतुमद्भावः नोक्तः घटः विषयभावापन्नः सन्निहितदेशकाल विशिष्टत्वम् अयं शब्दार्थः उभयं नास्ति अस्य ज्ञानस्य अतः कथं ज्ञानं विषयः भवति इति श्रुतप्रकाशिकायां व्याख्यातम्
एवञ्च घटादीनां यः प्रकाशः ज्ञातता तां ज्ञाततां प्रति अनुभूतिः कारणम् सा अनुभूतिः ज्ञाततया अनुमीयते चक्षुरादिकरणसन्निकर्षवत् अनुभूते सद्भावेव कारणम् घटादीनां प्रकाशः प्रकाशशब्दस्य प्राकट्यम् इत्यर्थः ज्ञातता इत्यर्थः घटादीनां प्रकाशस्य निष्पत्तौ चक्षुरादिसन्निकर्षः यथा कारणम् तद्वत् अनुभूति सद्भावः एव कारणम् अनुभूतेः ज्ञानं नास्ति अनुभूतिरेव कारणम् तदनन्तरम् अर्थगत कादाचित् प्रकाश अतिशयलिङ्गेन अनुभूतिः अनुभूयते तत्र अर्थः विषयः तत्र कादाचित्कत्वमस्ति कादाचित्कत्वात् इदं कार्यं कार्यत्वात् इदं सहेतुकम् इति अनुमानधारा उक्ता इदं यतः कादाचित्कम् अतः हेतु विशिष्टम् कार्यं कादाचित्कत्वात् कार्यं कार्यत्वात् सहेतुकम् स च हेतुः कः अनुभूतिरेव अनुभूतिः अनुमीयते तत्र अनुमानप्रकारस्तु अस्माभिः ज्ञातः एव किल इयं ज्ञातता घटत्वप्रकारकज्ञानजन्या घटत्वप्रकारकज्ञाततात्वात् इति अनुमानम् अथवा घटः घटत्वप्रकारकज्ञानविषयः घटत्वप्रकारकज्ञाततावत्वात् एवम् अनुमानप्रकारः ग्रन्थान्तरे उक्तः एव वर्तते एवं तर्हि अनुभूते अजडायाः अर्थवत् जडत्वम् आपद्यते तर्हि अनुभूतिः यदि अनुमीयमाना अनुभूतिशब्दस्य कोऽर्थः ज्ञानम् अनुभूतिः यदि अनुभूयमाना तर्हि अनुभवविषयत्वात् अनुभूतेः जडत्वम् आपद्यते अनुभवविषयः घटः यथा वा जडः भवति तद्वत् अनुभूतेरपि जडत्वं भवति तत्र पृच्छते किं नाम जडत्वं किं नाम अजडत्वम् इति प्रश्नः किमिदम् अजडत्वम् अतः जडत्वम् आपद्यते इति भवता उच्यते चेत् कीदृशजडत्वम् आपाद्यते इति चेत् किम् अजडत्वं नाम किम् स्वसत्तायाः प्रकाश अव्यभिचारः स्वसत्तायाः प्रकाश अव्यभिचारः अजडत्वं प्रकाश अव्यभिचरितसत्ताकत्वं स्वसत्ता अस्ति चेत् अवश्यं प्रकाशो भवति इत्येव यदि अजडत्वं भवता उच्यते सुखेपि भवति तत् सुखेपि अजडत्वापत्तिः सुखम् अस्ति मया सुखं न ज्ञायते इति कोऽपि व्यवहरति वा मम बहु सुखमस्ति भोः परन्तु मया न ज्ञायते लोके एवं व्यवहरन्ति जनाः मम आनन्दहेतवः आनन्दस्वरूपयोग्याः बहवः सन्ति परन्तु मया आनन्दः नानुभूयते इति वदेयुः तत्र समीचीनः पुत्रः भवति समीचीना पत्नी भवति ज्ञानमस्ति धनमस्ति कर्मानुष्ठानयोग्यता अस्ति सर्वम् अस्ति आनन्दहेतुः भगवच्चिन्तनमस्ति भगवद्विषयकं किञ्चित् ज्ञानमस्ति सर्वमस्ति इदं सर्वम् आनन्दहेतुः आनन्दहेतुरस्ति चेदपि मया आनन्दः नानुभूयते इति वक्तुं शक्यते परन्तु मया मम आनन्दः अस्ति मया आनन्दः नानुभूयते इति कश्चित् वदति चेत् कोऽर्थः आनन्दहेतुरस्ति आनन्दो नानुभूयते इत्येव अर्थः आनन्दः अस्ति आनन्दः नानुभूयते इति नास्ति प्रकाशाव्यभिचरितसत्ताकत्वं सुखे अतिव्याप्तम् अतः अजडत्वम् इत्यस्य अयं परिष्कारः नास्ति न हि कदाचिदपि सुखादयः सन्तः नोपलभ्यन्ते नञ्जुद्वयम् अतः अनुभूतिः स्वयमेव नानुभूयते अनुभूतिः स्वयमेव विषयः स्वस्य न भवति अर्थान्तरं स्पृशतः अङ्गुल्यग्रस्य स्वात्मस्पर्शवत् अशक्यत्वात् अर्थान्तरं स्पृशतः अङ्गुल्यग्रस्य स्वात्मस्पर्शः कथं भवितुमर्हति अर्थान्तरम् इयम् अङ्गुळी स्पृशति इयम् अङ्गुळी स्वामेव स्पृशति वा न स्पृशति तदेव उक्तमस्ति अङ्गुल्यग्रं यथात्मानं नात्मना स्पष्टुमर्हति
स्वांशेन ज्ञानमप्येवं नात्मानं ज्ञातुमर्हति इति वार्तिकमिति मन्ये, भट्टपादवार्तिकम्। एवञ्च प्राकट्येन ज्ञानम् अनुमीयते इत्येव वक्तव्यम् इति पूर्वपक्षः। तदिदम् अनाकलित अनुभवविभवस्य स्वमति विजृम्भितम्। यः तावत् अनुभवस्य वैशिष्ट्यं न जानाति तेन स्वमत्या इदं विजृम्भितम् उक्तम्। अनुभूति व्यतिरेकिणः विषयधर्मस्य प्रकाशस्य रूपादिवत् अनुपलब्धेः। अनुभूति व्यतिरिक्तः प्रकाशाख्यः कश्चित् धर्मः विषयगतः रूपादिरिव नोपलभ्यते। किञ्च भवता मया च अभ्युपेता अनुभूति, तया अनुभूत्यैव अशेषव्यवहारः उपपन्नश्चेत् प्रकाशाख्यधर्मकल्पनम् अनुपन्नम् इति। अत्र प्रकाशः न कल्पनीयः इति विषये श्रुतप्रकाशिकायां किञ्चित् खण्डनमस्ति। प्रकाशः प्रत्यक्षयोग्यो वा न वा? प्रत्यक्षयोग्यः न भवतीति सोऽपि न वदति। योग्यश्चेत् भवता कुतः नोपलभ्यते? मम घटज्ञानं जातम्, इयं ज्ञातता मयैव उपलब्धा, पार्श्वस्थेन भवता नोपलब्धा। घटस्तु सर्वेणापि उपलभ्यते किल। किञ्च अपेक्षाबुद्धिजन्यद्वित्वादिकं यथा तत्तत्पुरुषैकवेद्यं तद्वति इत्यपि वक्तुं न शक्यते। द्वित्वादिसङ्ख्याः पूर्वमेव सन्ति। एताः सङ्ख्याः अपेक्षाबुद्ध्या अभिव्यज्यन्ते इत्येव सिद्धान्तः। नैयायिकैः उच्यते द्वित्वादिसङ्ख्याः उत्पद्यन्ते इति। स सिद्धान्तः अस्माकं नास्ति। इदं तु ज्ञातव्यम्। श्रुतप्रकाशिकायां वर्तमानः अयं विशेषः। द्वित्वादिसङ्ख्याः पूर्वमेव सन्ति। दूषणान्तरमपि उक्तमस्ति यामुनाचार्यैः। अतीते अनागते च अर्थे कथं प्राकट्यसम्भवः, न हि धर्मिण्यसत्येव धर्मः सम्भवं ऋच्छति प्राप्नोति। अस्य श्लोकस्य अर्थस्तु स्पष्टः। अतीते दशरथे, अनागते कल्किनि च ज्ञाते प्राकट्यं कथं जायते, धर्मिणि असति कथं धर्मः सम्भवति इति प्रश्नः अत्र क्रियते। एतस्य सर्वस्यापि समाधानं तैः उच्यते। शास्त्रदीपिकायाम् एव उक्तमस्ति, सङ्ख्यादिकं यथा धर्मिणि असत्यपि भवति। दशरथ, राम, कृष्ण, मुकुन्द, देवदत्त, गोविन्दाः इति कश्चित् वदति मन्यताम्। तत्र केचित् पूर्वम् अभवन्, इदानीं न सन्ति। तेषु बहुत्वसङ्ख्या कथम्? अनाधारे आधाररहिता बहुत्वसङ्ख्या कथं जायते? तद्वद् इति उक्तमस्ति। प्रतियोगित्वादिकं कथं धर्मे असति भवति? घटो नास्ति इत्युच्यते। तत्र भूत भविष्यत् सहिताः सर्वेपि घटाः अत्र प्रतियोगिनः। सायं सामान्याभावः किल, तत्र का गतिः इत्यादिकं तैरुच्यते। परन्तु आळवन्दर् अभिप्रायः कथं सङ्गच्छते इति चेत्, सत्यं केचित् धर्माः आधाररहितापि भवेयुः। नाम ते धर्माः प्रतियोगित्वादयः अस्माकं सिद्धान्ते तत्तत्स्वरूपविशेषाः। सङ्ख्याविषये अस्माभिः अतिरिक्तत्वं तु न स्वीक्रियते। सङ्ख्यापि तत्र तत्तत्स्वरूपा, अतः न दोषः, सिद्धान्ते दोषः नास्ति। परन्तु अत्र श्रुतप्रकाशिकायां यद् अनुदितं तत् परमतानुसारेण सङ्ख्याः सन्ति किल इति।
अतः अनुभूतिः नानुमीयते, अनुभूतेः अनुमानं न स्वीक्रियते। अस्तु, ज्ञानान्तरेण अनुमानं सिद्धं भवतु इति चेत् ज्ञानं मानसप्रत्यक्षग्राह्यं क्षणिकत्वे सति आत्मविशेषगुणत्वात् सुखदुःखप्रयत्नादिवत् इति तार्किकेण उक्तम्। इति चेत् तदपि नोच्यते। क्षणिकत्वे सति आत्मविशेषगुणत्वात् इति भवता उच्यते। क्षणिकत्वं गुणत्वञ्च ज्ञानस्य अस्माभिः न स्वीक्रियते। अस्माभिः भगवतः पक्षे श्रीभाष्यकारसिद्धान्ते न स्वीक्रियते। तत्र भवतां कश्चित् प्रश्नस्य इदम् अद्वैत अनुवादः। अद्वैत अनुवादे आत्मविशेषगुणत्वं ज्ञानस्य अस्माभिः न स्वीक्रियते, क्षणिकत्वं न स्वीक्रियते इति स्वसिद्धान्तरीत्या कथं श्रुतप्रकाशिकायां वर्तते इति। अयम् आशयः अद्वैतिभिरपि ज्ञानस्य क्षणिकत्वं तु न स्वीक्रियते। यावत्पर्यन्तं द्वितीयज्ञानं भवति तावत्पर्यन्तं ज्ञानं भवति इति स्वीक्रियते। अतएव धारावायुस्थले धारावायुज्ञानमेव तैः न स्वीक्रियते। क्षणिकत्वं तेषां मते नास्ति। आत्मविशेषगुणत्वं तैः न स्वीक्रियते। अन्तःकरणपरिणामः वृत्तिः इति स्वीक्रियते। अनुभूतिश्चेत् चैतन्यं, वृत्तिश्चेत् अन्तःकरणपरिणामः। आत्मविशेषगुणत्वं तेषां मतेऽपि नास्ति। अथवा अस्माकं मतानुसारेण इदं वक्तुं शक्यते, इतः परं यद् अनुमानम् आगच्छति तद् अनुमानम् अस्माकमपि इष्टम्। अयं सूक्ष्मः विषयः। इतः परं यद् अनुमानम् आगच्छति तद् अस्माकं सिद्धान्तेऽपि इष्टमेव अनुमानं भवति। दृष्टान्तः उक्तः सुखदुःखप्रयत्नादिवत् इति। स च दृष्टान्तः अयुक्तः। सुखदुःखादिकमपि क्षणिकत्वगुणत्व शून्यमेव। अस्माकं सिद्धान्ते सुखदुःखादिकं धर्मभूतज्ञानस्य परिणामविशेषः। धर्मभूतज्ञानं तु द्रव्यम्। अतः क्षणिकत्व आत्मगुणत्वयोः दृष्टान्तेऽपि अभावः इति रीत्या इदम् अनुमानं खण्ड्यते। ज्ञानं मानसप्रत्यक्षग्राह्यं क्षणिकत्वे सति आत्मविशेषगुणत्वात् सुखदुःखप्रयत्नादिवत् इति। तर्हि अनुभूतिः कथं सिद्ध्यति? सर्वं साधयन्ती अनुभूतिः स्वयमेव सिद्ध्यति इति। सर्वं साधयन्ती इयम् अनुभूतिः स्वयमेव सिद्ध्यति। अस्य तु अन्यापेक्षा नास्ति। तदेव पश्यतां सर्वशून्यत्वाद् बिभ्यतां सदां गति स्वयं प्रकाशत्वाद् ऋते नान्योपलभ्यते इति आळवन्दाशीसूक्तिः। तदेव अपश्यतां सर्वशून्यत्वात् बिभ्यतां सतां। तत्र सर्वशून्यत्वात् ये बिभ्यति, सर्वशून्यत्ववादः भविष्यति इति। कोऽर्थः इति चेत् सर्वं साधयन्ती इयम् अनुभूतिः इत्यस्ति किल, तत्र व्याख्यानं कृतमस्ति। इदं ज्ञानान्तरसिद्धं नास्ति, स्वयमपि सिद्धं न भवति चेत् सर्वशून्यत्वे पर्यवस्यति। संविदः शून्यत्वेन तदधीनसिद्धि सर्वं शून्यं स्यादिति स्वयं प्रकाशत्वम् अवश्यम् अङ्गीकर्तव्यम् इति आळवन्दाशीसूक्तिरपि अस्ति। अनेनैव अस्माभिः ज्ञायते। अत्र मध्ये पूर्वमीमांसकमतखण्डनं यदस्ति तत् खण्डनकाले
या श्रीसूक्तिः सा श्रीसूक्तिः अद्वैत मतानुवाद मात्रं न श्रेष्ठापि वर्तते इति मन्तव्यम्। अन्यथा पुनः पुनः आळन्दा श्रीसूक्तिः किमर्थम् अत्र प्रमाणीक्रियते? तदेव अपश्यतां सर्वशून्यत्वाद् बिभ्यतां सतां गतिः स्वप्रकाशत्वादृते नान्या उपलभ्यते। अनुभूति अनन्याधीन स्वधर्म व्यवहार स्वसंबंधात् अर्थांतरे तद्धर्म व्यवहार हेतुत्वात् रूपादिवत् इति अनुमानम्। यः स्वसंबंधात् अर्थांतरे युद्धर्म व्यवहार हेतुः सः तयोः स्वस्मिन् अनन्याधीनो दृष्टः। यथा रूपादिः चाक्षुषत्वादौ रूपादिर्हि पृथिव्यादौ स्वसंबंधात् चाक्षुषत्वादि जनयन् स्वस्मिन् न रूपादिसंबंधाधीनः चाक्षुषत्वादौ। अतः अनुभूतिः आत्मनः प्रकाशमानत्वे प्रकाशते इति व्यवहारे च स्वयमेव हेतुः इति ग्रन्थः। अत्र अनुमानद्वयं विवक्षितम्। अनुभूतिः अनन्याधीन स्वधर्म स्वसंबंधात् अर्थांतरे तद्धर्म हेतुत्वात्। अनुभूतिः अनन्याधीन स्वव्यवहार स्वसंबंधात् अर्थांतरे तद्व्यवहार हेतुत्वात् इति। उदाहरणम् उच्यते रूपादिः इति। प्रथमानुमानं प्राकट्यम् अंगीकृत्य, द्वितीयानुमानं प्राकट्यम् अनंगीकृत्य समन्वयः क्रियते मया। दृष्टान्ते रूपं स्वसंबन्धात् घटादौ चाक्षुषत्वं जनयति। घटश्चाक्षुषः कुतः भवति? रूपसम्बन्धात् भवति। रूपस्य चाक्षुषत्वे इतराधीनं नास्ति। रूपं घटे चाक्षुषत्व व्यवहारं जनयति। घटश्चाक्षुषः इति व्यवहारं प्रति रूपं कारणम्। रूपस्य चाक्षुषत्व व्यवहारं प्रति अन्यत् किमपि न कारणम्। तद्वत् अनुभूतिः स्वसंबन्धात् अर्थान्तरे घटादौ प्राकट्यं जनयति। प्रकाशते इति व्यवहारं जनयति। स्वस्य प्राकट्ये ज्ञानस्य प्राकट्ये अथवा ज्ञानस्य प्रकाशते इति व्यवहारे च ज्ञानम् इतरापेक्षं नास्ति। कथारूपेण इदम् अनुमानम् एवमेव वक्तुं शक्यते। अत्र कापि अनुपत्तिर्नास्ति किल, परन्तु दलप्रयोजनादिकं वक्तव्यम्। अनुभूतिः अनन्याधीन स्वधर्म व्यवहार इत्यस्ति। अत्र तत्त्वटीकायां दलप्रयोजनं वर्तते, श्रुतप्रकाशिकायां दलप्रयोजनं वर्तते। श्रुतप्रकाशिका दलप्रयोजनम् अनुसृत्यैव तत्त्वटीका दलप्रयोजनमपि वर्तते। ईषत् भेदः स्यात्। श्रुतप्रकाशिकैव मूलम्। प्राकट्यम् अभ्युपगम्य तदुपजीवनेन प्रथमानुमानं तद अनुपजीवनेन द्वितीयानुमानम् इति पूर्वमेव उक्तमस्ति। किमर्थं प्राकट्यम् अभ्युपगम्य इदम् अनुमानम् उक्तं चेत् प्राकट्याभ्युपगमेपि स्वप्रकाशत्वे अनुपत्तिर्नास्ति इति प्रतिपादनम् एको विषयः। द्वितीयः विषयः प्राकट्यं परेण स्वीकृतमस्ति, तत् स्वीकृत्यैव अनुमानं क्रियते चेत् उपपत्तिरपि भवति इति। अत्र साध्यकोटौ विचारः क्रियते। धर्मवत्वं साध्यम्,
अनन्याधीनधर्मवत्वं वा साध्यं भवतु। तथा सति अनुभूतित्वरूपधर्ममादाय सिद्धसाधनम्। अनुभूतित्वं धर्मः, अनन्याधीनधर्मः। स च धर्मः अनुभूतो वर्तेते इति सिद्धमेव इति कृत्वा धर्मवत्वम् अनन्याधीनधर्मवत्वं च न साध्यं केवलं, किन्तु अनन्याधीनस्वधर्मत्वं साध्यम्। स्वधर्मो नाम स्वस्य धर्मः, स्वोत्पाद्यतया स्वसंबंधी धर्मः स्वधर्मः। स्वोत्पाद्यतया स्वसंबंधी यो धर्मः सः धर्मः अत्र स्वधर्मपदेन विवक्षितः। केवलं स्वधर्मः इत्युक्तौ पुनः स्वधर्मः इति कथनेपि सिद्धसाध्यता भवत्येव, सिद्धसाध्यता भवत्येव किल। स्वधर्मः स्वम् अनुभूतिः, अनुभूतेर्धर्मः अनुभूतित्वं, तद् अनन्याधीनमेव भवति। किं साध्यते अत्र? अतः स्वोत्पाद्यतया स्वसंबंधी यो धर्मः सः धर्मः अनन्याधीनः। अनुभूत्युत्पाद्यतया अनुभूतिनिष्ठो यो धर्मः प्रकाशाख्यो धर्मः सः अनन्याधीनः। अनुभूतित्वं तु स्वोत्पाद्यतया स्वसंबंधी धर्मः नास्ति, अतः न सिद्धसाधनम्। तत् कथं लभ्यते इति चेत् तत्र वदति परत्र स्वसाध्यधर्मः यः तत्सजातीयधर्मः स्वधर्मशब्दार्थः। परस्मिन् पदार्थे घटपटादौ स्वसाध्यः यः धर्मः प्रकाशाख्यो धर्मः प्राकट्याख्यो धर्मः तद् अत्यन्तसजातीयः धर्मः अत्र स्वधर्मपदेन विवक्षितः। इदं कथं लभ्यते चेत् अर्थान्तरे तद्धर्म हेतुत्वादिति ग्रन्थेन इदं लभ्यते। परत्र स्वसाध्य अत्यंत सजातीय धर्मः इत्युक्तं किल। परत्र स्वसाध्य अत्यंत सजातीय धर्मः इति कथनस्य प्रयोजनमपि किञ्चिदस्ति। दृष्टान्ते अन्यथा साध्यवैकल्यं भवति। रूपे रूपित्वं तु न भवति किल। रूपे रूपित्वं तु नास्ति इति कृत्वा दृष्टान्ते साध्यवैकल्यम्। दृष्टान्ते रूपे रूपित्वं नास्ति। रूपं हि घटे रूपित्वम् आपादयति, स्वस्मिन् रूपित्वं नापादयति। अतः दृष्टान्ते साध्यवैकल्यम् इति दृष्टम्। तत्र उक्तं धर्मशब्देन परत्र स्वसाध्य धर्म अत्यन्त सजातीय धर्मः विवक्षितः। घटे स्वसाध्य धर्मः साक्षिषत्वं स्वसंबन्धात् रूपसंबन्धात् परत्र उत्पाद्यमानः यः धर्मः साक्षिषत्वरूपधर्मः तत्सजातीयधर्म एव अत्र स्वसाध्यधर्मः इति स्वधर्मः इत्यनेन विवक्षितः। पुनः प्रश्नः परत्र घटे स्वसाध्यधर्मः रूपित्वधर्मः तद् अत्यन्तसजातीयधर्मः अत्र आपादयितुं शक्यते किल चेत् स्वावश्यं भाविधर्मः इति अपि योजनीयम्। रूपित्वं स्वावश्यं भाविधर्मः न। रूपे रूपित्वं न अवश्यं भाविधर्मः। रूपे रूपित्वं न अवश्यं भाविधर्मः, अतः न दोषः। एवञ्च परत्र स्वसाध्यधर्म अत्यन्त सजातीय स्वावश्यं भाविधर्मः सः धर्मः प्रकाशः एव, तत्र चाक्षुषत्वं भवति।
एवमेव दण्डान्तरनिरपेक्षं स्वस्मिन् दण्डित्वम् अनापादयति दण्डे व्यभिचारः स्यात् इति प्रश्नोपरिहतः। तत्र दण्डान्तरनिरपेक्षं स्वस्मिन् दण्डित्वं न आपादयति दण्डः। साध्यवैकल्यं जातं, साध्यं नास्ति तत्र, हेतुरस्ति चेत् दण्डित्वं तावत् स्वावश्यं भावे धर्मः नास्ति इत्यभिप्रायः। अनन्तरं वदामि।